नमस्कारः। अस्माकं व्याकरणवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति स्थानिवद्भावः इति। तत्र किञ्चित् पुनस्मरणं कृत्वा अग्रे गच्छेम। तर्हि स्थानिवद्भावः नाम कः इति अत्र कः वदति? लक्ष्मीभगिनी वदति वा? आं भगिनी, प्रयत्नं करिष्यामि। स्थानिवद्भावः इति केवलं स्थानिवद्भावः इत्यस्य अर्थः एतादृशं स्यात् यत्र आदेशः भवति षष्ठीविभक्त्या स्थाने उच्यते चेत् तत्र तस्य स्थाने यथा आदेशः भवति स्थानिनः धर्माः आदेशे अपि अध्यारोपणं भवति इति स्थानिवद्भावेन केवलं स्थानिवद्भावः इत्यस्य अर्थः स्यात्। इत्युक्ते यत्र स्थानिनः स्थाने आदेशः भवति स्थानिनः सर्वे धर्माः आदेशे अपि अध्यारोप्यते इति स्थानिवद्भावः इत्यस्य अर्थः स्यात्। स्थानिवतादेशु अनल्विधौ इत्यस्य अर्थः वा भगिनी पृष्टवती? आमाम् आमां, स्थानिवतादेशु अनल्विधौ इत्यपि स्वीकृत्य वदतु। स्थानिवतादेशु अनल्विधौ इत्यत्र तु यत्र आदेशः भवति स्थानिनः सर्वे धर्माः आदेशे अध्यारोप्यते, किन्तु अनल्विधौ तादृश अध्यारोपणं मा भवतु इति अर्थः। इत्युक्ते अल्विधिः यत्र भवति तृतीयसूत्रे इत्युक्ते तृतीयकाले यत् सूत्रं भवति तत्र अल्विधिः अस्ति चेत् तादृश अल्विधिः न प्रवर्तते इति अर्थः। इत्युक्ते स्थानिनि यदि अल्विधिः स्थानिनि यत्र अस्ति चेत् तादृशधर्मः आदेशे अध्यारोपणं कर्तुं न शक्यते इति अर्थः अस्ति। तर्हि अत्र प्रथमकाले स्थानी भवति, द्वितीयकाले सूत्रं स्यात्, आदेशानुसारं सूत्रं भवति, तृतीयकाले पुनः कश्चन विधिः स्यात्, तत्रापि किञ्चित् सूत्रं स्यात्। तस्मिन् सूत्रे यदि अल्विधिः आश्रित्य यत् कोऽपि कार्यम् अस्ति चेत् तादृशकार्यं न भवति इति स्थानिवतादेशु अनल्विधौ इति सूत्रस्य अर्थः। सम्यक् सम्यक्, बहु सम्यक्, समीचीनम्। इत्युक्ते सामान्यतया आदेशः स्थानिवत् भवति। स्थानिनि ये गुणधर्माः सन्ति ते सर्वे धर्माः आदेशे अपि अध्यारोपिताः भवन्ति, परन्तु यदा तत्र कश्चन विधिः अस्ति सः विधिः स्थानिनि यः अल्वर्णः अस्ति तम् अल्वर्णम् आश्रित्य प्रवर्तते, तदानीं स्थानिवद्भावः न भवति। स्थानिवतादेशो अनल्विधौ इत्यनेन सूत्रस्य निवर्तनार्थं सूत्रस्य निवृत्तिः भवति। इत्युक्ते सूत्रस्य कार्यं न भवति, सूत्रस्य निषेधार्थं स्थानिवतादेशो अनल्विधौ इत्यस्य कार्यं भवति, यत्र विधिः अल्वर्णम् आश्रित्य प्रवर्तते इति स्मर्तव्यम्। स्थानिवतादेशो अनल्विधौ इत्यनेन सूत्रस्य प्रवर्तनार्थं नास्ति, सूत्रस्य निवर्तनार्थम् एव स्थानिवतादेशो अनल्विधौ इत्यस्य कार्यं। सामान्यतया सर्वत्र स्थानिवद् भवति, तत्र क्लेशः नास्ति, परन्तु यत्र स्थानिवद्भावम् आश्रित्य सूत्रं प्रवर्तयितुम् इच्छामः तदानीं सूत्रं प्रवर्तयितुं न शक्नुमः, यतोहि अत्र निषेधः वर्तते। अत्र इदं स्थानिवतादेशो अनल्विधौ इति सूत्रं तु विधायकसूत्रमपि अस्ति, अतिदेशसूत्रम् इत्युक्ते विधायकसूत्रम् इति साक्षात् कार्यस्य विधानम् इति नास्ति, परन्तु तत्र विधिः इत्युक्ते स्थानिवद्भावः विधीयते। स्थानिवद्भावः विधीयते इत्युक्ते तत्र अतिदेशः एव अत्र कार्यमस्ति। परिभाषासूत्रमपि भवितुमर्हति वा? परिभाषासूत्रमपि अस्ति, यत्र आवश्यकं तत्र अस्य प्रयोगः भवति। परिभाषासूत्रमित्यपि अस्ति। तर्हि सामान्यतया स्थानिवतादेशः कुत्र कुत्र भवति
इति चेत् अत्र स्थानी धातुः अस्ति चेत् आदेशः अपि धातुः, स्थानी अङ्गं चेत् आदेशः अपि अङ्गं, स्थानी प्रत्ययः कृत्वा तिङ् वा तद्धितप्रत्ययः वा सुप्रत्ययः वा तदानीम् आदेशः अपि तादृशप्रत्ययः भवति। कृत्संज्ञकः तद्धितसंज्ञकः सुप् प्रत्ययः तिङ् प्रत्ययः इति आदेशः अपि भवति। स्थानी अव्ययं चेत् आदेशः अपि अव्ययं भवति, स्थानी पदम् अस्ति चेत् आदेशः अपि पदं भवति इति सामान्यनियमः अस्ति। स्थानिवद्भावस्य स्पष्टतया अवगमनार्थं सोपानत्रयम् अथवा कालत्रयम् अस्माभिः कल्पनीयं। प्रथमकाले स्थानी कः इति अस्माभिः अवगन्तव्यम्, अनन्तरं द्वितीयकाले आदेशः कः, अनन्तरं तृतीयकाले किं सूत्रं वयं प्रवर्तयितुम् इच्छामः, तत्र सूत्रस्य निमित्तानि कानि, तृतीयकाले यत् विधिसूत्रमस्ति तस्य निमित्तानि कानि, तेषु निमित्तेषु स्थानिनि यः अल्वर्णः अस्ति तम् अल्वर्णम् आश्रित्य प्रवर्तयितुम् इच्छामः वा इति प्रश्नः। इत्युक्ते तत्र तृतीयकाले यत् विधिसूत्रमस्ति तत्र निमित्तं वयं पश्यामः चेत् तत्र प्रायेण एवं भवति निमित्तं। जलादिप्रत्यये परे, अजादिप्रत्यये परे, अथवा अजन्तधातुः, हलन्तधातुः, जलन्तधातुः, जलन्तम् अङ्गम् इति एवं रीत्या तत्र निमित्तं भवति। तादृशजलन्तत्वम् अजन्तत्वं हलन्तत्वं यः कोऽपि अल्वर्णः भवतु तादृशवर्णः तु स्थानिनि एव अस्ति, आदेशे नास्ति इति कृत्वा अस्माकं संशयः अस्ति। स्थानिवद्भावेन इदं सूत्रं प्रवर्तयितुं शक्नुमः वा न वा इति प्रश्नः। यदि जलादिप्रत्ययः जलन्तप्रत्ययः हलन्तप्रत्ययः इति सर्वं तत्र आदेशे साक्षात् अस्ति चेत् तदानीं स्थानिवद्भावस्य चिन्तनं नास्ति, यतोहि आदेशे एव निमित्तं पूरितम्, अतः स्थानिवद्भावस्य चिन्तनं नास्ति। परन्तु यदा तादृश अल्वर्णः स्थानिनि अस्ति परन्तु आदेशे नास्ति तदानीम् अस्माकं संशयः, इदं सूत्रं प्रवर्तयितुं शक्नुमः वा न वा इति प्रश्ने सति तदानीं वयं परिशीलनं कुर्मः चेत् अत्र विधिसूत्रे यद् निमित्तमस्ति तद् निमित्तम् अल्वर्णम् आश्रित्य अस्ति, अतः इदं विधिसूत्रम् अल्विधिः अस्ति, अतः स्थानिवद्भावः न भवति इति अस्माभिः ज्ञायते। तर्हि अत्र मुख्यवार्ता का इति चेत् तृतीयकाले यद् विधिसूत्रमस्ति तत्र निमित्तानि कानि इति अस्माभिः तत्र द्रष्टव्यानि भवन्ति। तर्हि इदानीं तत्र अल्विधि इत्यस्य विषये अत्र अल्विधि इत्यस्य समस्तपदस्य विग्रहवाक्यं कः वदति? सरस्वती भगिनी वदतु, विग्रहवाक्यं कथं वक्तुं शक्नुमः? अल्विधिः कर्मधारय भवति वा? विधिः अल् वर्णेन अल् प्रत्याहारेण भवति। अल् विधिः इति अत्र प्रतिध्वनिः, कर्मधारयः इति न, अत्र चतुर्प्रकारकः अस्ति इति उक्तं खलु, चतुर्प्रकारकम् अस्ति इति उक्तं खलु। अलाविधिः षष्ठी, अलाविधिः अल्विधिः इति पञ्चमी तत्पुरुषसमासः, अलः इति तत्र पञ्चम्यन्तम् अस्ति, पुनः अलः विधिः षष्ठी तत्पुरुषसमासः, तृतीया पञ्चमी षष्ठी तथा सप्तमी तत्पुरुषः न वा? एवं, परन्तु विग्रहवाक्यं कथं वक्तव्यं तद् अहं न जानामि भगिनि। अलाविधिः अस्तु, तर्हि अलाविधिः प्रथमरीतिः अस्ति यत्र तृतीया तत्पुरुषः भवति। अलो विधिः इत्युक्ते अलः विधिः सन्धि भूत्वा अलो विधिः भवति, पञ्चमी तत्पुरुषः, तथैव षष्ठी तत्पुरुषः अपि अलो विधिः भवति, तथा सप्तमी अस्ति तदा अली विधिः एवं भवति तस्य समीचीनं।
तर्हि तृतीयतत्पुरुषः इति वदामः चेत् अर्थः कः? अलाविधि इत्यस्य अर्थः अलाविधिः इत्युक्ते आदेशः, यः आदेशः आगच्छति सः आदेशः स्थानिवद्भावः न प्राप्नोति। पुनः वदतु। द्वारा एवं भवति नाम तृतीया तत्पुरुष इत्युक्ते द्वारारूपेण इत्युक्ते यथा तृतीया साधनद्वारा रूपेण भवति, अतः तत्र तथैव कार्यं भवति यत्र यत् कथं वक्तव्यम्, अलाविधिः इत्युक्ते प्रतिध्वनिः अस्ति। अलाविधिः इत्युक्ते तत्र अल् वर्णद्वारा कार्यम् इत्युक्ते कथञ्चित् कार्यं तत्र साक्षात् अल् वर्णः पूर्वम् अस्ति वा परम् अस्ति वा इति नास्ति। इत्युक्ते अल् वर्णात् पूर्वं कार्यं वा अल् वर्णात् परं कार्यं वा अल् वर्णस्य स्थाने कार्यं वा इति नास्ति, परन्तु कथञ्चित् कार्यं जायते अल् वर्णद्वारा। यथा अत्र व्यूढोरस्केन इत्यत्र अस्माभिः दृष्टं, तत्र नत्वस्य विषये चिन्तनं यदा भवति तदानीं तत्र अल् वर्णद्वारा नत्वं भवति, परन्तु अल् वर्णः यत्र कार्यं यत्र नत्वं भवति तत्र साक्षात् पूर्वं नास्ति, साक्षात् परं नास्ति, अल् वर्णस्य स्थाने कार्यम् इति नास्ति इति कृत्वा तत्र कथञ्चित् किञ्चित् दूरं स्थित्वा कार्यं साधयति इति कृत्वा तत्र अल् वर्णद्वारा कार्यं। पञ्चमी तत्पुरुषः इत्युक्ते अलः परम् अस्ति तदा कार्यं भवति। तर्हि दिव औट् अस्य उदाहरणमस्ति। तर्हि इकोयञ्चि सूत्रस्य तदस्माभिः दृष्टम्, इदानीं पश्यामः, परन्तु अल् वर्णात् परं कार्यमस्ति। षष्ठी इत्युक्ते तस्य स्थाने एव अल् वर्णस्य स्थाने एव कार्यं, स्थाने एव कार्यं भवति। सम्यक्। अल् वर्ण परे अस्ति, पूर्वं कार्यं भवति। सम्यक् सम्यक् समीचीनं। तर्हि इदानीं प्रथम उदाहरणमस्ति अलाविधिः, तृतीयतत्पुरुषसमासस्य उदाहरणम्। अस्तु भगिनी, धन्यवादः। इदानीम् अनिमा भगिनी वदतु, अलाविधिः इत्यत्र उदाहरणं किं, तत्र किम् उक्तमासीत् स्थानिवद्भावस्य विषये? आं भगिनि, नमस्ते भगिनि। व्यूढोरस्केन इति अस्ति पदं, तत् कथं भवति चेत् व्यूढम् उरः यस्य सः इति बहुव्रीहेः, अनन्तरं व्यूढ उरस्क इति भवति। तत्र सकारस्य विसर्गः भवति सोपदादौ इति सूत्रेण, अतः तत्र विसर्गः इदानीं दृश्यते, परन्तु इदानीं वयं टा प्रत्यय सुबन्तपदं यदि निर्मातुम् इच्छामः तत्र व्यूढोरस्केन इति भवति, तत्र सकारः एव भवति, अतः विसर्गस्य स्थाने इदानीं सकारः अस्ति। विसर्गस्य गुणः सकारे भवति वा इति द्रष्टव्यं। कदा? यथा तत् नत्वस्य प्रसङ्गः आगच्छति। अत्र अट्कुप् वाङ्नुं व्यवाय अपि सूत्रेण रेफानन्तरम् अट् कुप् कवर्गः पवर्गः विसर्गः अपि तत्र भवति। विसर्गः अस्ति चेदपि रेफानन्तरं नकारम् अस्ति चेत् तत्र णत्वं भवति, परन्तु इदानीं सकारः अस्ति, अतः विसर्गस्य गुणः सकारे भवति चेत् तथापि
नत्वं भवति इति अल्विधिः नास्ति चेत् भवति। अत्र विषयः अस्ति तत्र अल्विधिः तत्र भवति वा इति। अत्र उक्तम् अस्ति अलाविधिः इत्यनेन सकारस्य स्थानिवद्भावः न भवति। अला इत्युक्ते किं, तत् नकारस्य नत्वस्य बाधा भवति। तत्र विसर्गस्य गुणः सकारे न भवति, गुणः न भवति, अतः तत्र सकारमेव दृश्यते, तत्र नत्वं न भवति। यूढोरस्केन इति एव पदं तिष्ठति। समीचीनं, बहु सम्यक् भगिनि। भगिनी एकः प्रश्नः अस्ति, प्रश्नः अस्ति द्वारसम्बन्धे। द्वार अर्थः कः? अर्थात् यदि अत्र शब्दस्ति, एकक्षणः केवलं पठामि। अयोगवाहेषु शब्दस्ति, विसर्गः अयोगवाहेषु अन्तर्गत अस्ति, परन्तु अयोगवाहेषु तु अत्र अन्य शब्द अपि जिह्वा, मूली, अनुस्वार इत्यादि, परन्तु प्रश्न उदेति विसर्ग विसर्ग स्थाने अस्ति, तर्हि विसर्ग आदेश सकार अस्ति, परन्तु अट्कवाङ् अंतर्गत विसर्ग प्रत्याहार अंतर्गत अपि गण्यते। तर्हि एव द्वारा वदामि अत्र तृतीयसम्बन्धे एव कोऽपि अन्य न तर्हि एव इति न, तर्हि एव इति न। तत्र द्वारा इत्युक्ते अत्र यत्र कुत्रापि यस्मिन् कस्मिन्नपि तत्र अन्यत् उदाहरणमपि भवितुम् अर्हति। यत्र एकः वर्णः अस्ति, तत् कुत्रचित् दूरम् अस्ति, तस्य किञ्चित् दूरम् अन्यत्र कार्यं जायमानम् अस्ति चेत् तदानीं द्वारा इति वदामः। इत्युक्ते यथा अत्र विसर्गः एकत्र अस्ति, इदानीं व्यूढोरस्क इत्यत्र सकारस्य एव विसर्ग आदेशः आसीत्। व्यूढोरस्क इति अस्ति। योगः इन इत्यत्र नकारस्य णत्वम् इन। तर्हि इदानीं तत्र विसर्गस्य अनन्तरं ककारः अस्ति, अनन्तरम् अकारः, अनन्तरम् एकारः अस्ति, अनन्तरं नकारः अस्ति। अतः विसर्गस्य साक्षात् परं कार्यमिति नास्ति। नत्वं तु नकारे अस्ति, विसर्गस्य साक्षात् परं नास्ति, विसर्गस्य साक्षात् पूर्वं नास्ति, अव्यवहितपूर्वं नास्ति, परन्तु कुत्रचित् दूरम् अस्ति खलु। विसर्गः अस्ति, तदनन्तरं ककारः अस्ति, एकारः अस्ति, परन्तु कथञ्चित् निमित्तमस्ति। विसर्गः अत्र निमित्तमस्ति, णत्वस्य निमित्तमस्ति। तर्हि विसर्गद्वारा कार्यम् अत्र साधयितुं शक्नुमः वा इति प्रश्ने सति विसर्गः एव अल्वर्णः अस्ति। अत्र अलाविधिः इति यद् वदामः, अत्र विसर्गः एव अलाविधिः अस्ति। यतोहि विसर्गस्य द्वारा नत्वकार्यं भवितुम् अर्हति, नत्वकार्यं भवितुम् अर्हति। तादृशविसर्गः कार्यात् साक्षात् पूर्वं नास्ति, कार्यस्य स्थानं नास्ति। कार्यस्य स्थानम् अस्ति नत्वं, नकारः, दन्त्यनकारः एव कार्यस्य स्थानं, तत्र एव नत्वं भवितुम् अर्हति, तदेव कार्यस्थानम्। इदानीं विसर्गः तस्मात् साक्षात् पूर्वम् अस्ति वा इति चेत् न, साक्षात् पूर्वं नास्ति। विसर्गस्य साक्षात् पूर्वं कार्यमस्ति वा इति चेत् न, विसर्गस्य साक्षात् परं कार्यमस्ति वा इति चेत् न, तत्र मध्ये व्यवधानम् अस्ति। विसर्गस्य स्थाने कार्यमस्ति वा इति चेत् न इति कृत्वा अत्र अधःविधिः, अलहविधिः, अलिविधि इति नास्ति। अलाविधि इत्युक्ते अल्वर्णस्य द्वारा कार्यं भवति, साक्षात् परं नास्ति, परन्तु अल्वर्णः निमित्तमस्ति। अत्र विसर्गः निमित्तमस्ति। विसर्गः सकारे अध्यारोपयितुं शक्नुमः वा न वा इति अस्तु मूलप्रश्नः। धन्यवादः।
तर्हि अत्र अलाविधिः इति वयं वदामः चेत् अत्र इदानीं धन्यवादः महोदय। इदानीं तत्र कः वदति तत्र शोभा भगिनी? आम् भगिनी, कश्चन प्रश्नः, क्षम्यताम् भगिनी। अत्र लिखितं यत् विसर्गः अयोगवाहेषु अन्यतमः इति कृत्वा अट् प्रत्याहारे परिगण्यते इति उक्तं खलु। तत्र तत् कथं भवति इत्युक्ते विसर्ग अयोगवाहेषु भवति सत्यं, किन्तु अट् प्रत्याहारे तस्य परिगणनं कथं भवति? अट् प्रत्याहारे कथं भवति इति विस्तृतचर्चा वर्तते भाष्ये, महाभाष्ये विस्तृतचर्चा वर्तते। तद् कदाचित् अनन्तरं पश्यामः। परन्तु इदानीं तत्र अट् प्रत्याहारे अस्ति इति स्वीकरोतु। विसर्गः कथम् अट् प्रत्याहारे अस्ति इति भिन्नवार्ता, परन्तु विसर्गः, यतोहि विसर्गस्य स्थाने सर्वत्र सकारादेशः जायते खलु, अतः विसर्गः अल्वर्णः इति अवगन्तुं शक्नुमः। अल्वर्णस्य स्थाने एव अल्वर्णादेशः भवति। विसर्गः अल्वर्णः नास्ति चेत् तस्य स्थाने कथं वा अल्वर्णादेशः भवति? सकारादेशः भवति खलु विसर्गस्य स्थाने बहुत्र। किन्तु माहेश्वरसूत्रे तु न परिगणितं विसर्गः। माहेश्वरसूत्रे तु न परिगणितं, परन्तु अट् प्रत्याहारे अस्ति इति परिगण्यते। एतादृशप्रसङ्गेषु अट् प्रत्याहारे विसर्गः अस्ति इति परिगणय्य अत्र कार्यं भवति वा न वा इति चिन्तनं। तत्र अस्मिन् विषये इतोपि किञ्चित् वक्तव्यं चेत् अग्रिमसप्ताहे अहं वक्ष्यामि। अत्र कथं तत्र किं तत्र का चर्चा अस्ति इति तदनन्तरं वक्ष्यामि। परन्तु अत्र विसर्गः अट् प्रत्याहारे अस्ति इति स्वीकृत्य अत्र कार्यं भवति न वा इति चिन्तनम्। अस्तु भगिनि, धन्यवादः। नमस्ते भगिनी, विजयलक्ष्मी, विलम्बः। नमस्कारः। तर्हि इदानीम् अत्र नमस्कारः। संशयः अस्ति, पृच्छामि वा? आम्। तत्र अनुस्वारः तु अन्तर्भवति किल? तत्र नुम् इत्यनेन अनुस्वारस्य गणनं भवति किल तत्र अट् प्रत्याहारे? अट् प्रत्याहारेण नुम् इत्यनेन अनुस्वारस्य क्षम्यताम्, अट् नुम् इत्यस्य अनुस्वारः भवति, परन्तु विसर्गस्य चर्चा कुत्रापि न दृष्टं मया अपि। तत्र अग्रिमसप्ताहे वदतु किञ्चित्। अट् प्रत्याहारे अस्ति इति परिगण्यते। प्रत्याहारे अस्ति इति परिगण्यते। तर्हि जिह्वामूलीयः उपध्मानीयः अपि भवति वा तस्मिन् अयोगवाहाः इत्यस्य कारणेन? अयोगवाहः इति कृत्वा जिह्वामूलीयः उपध्मानीयः सर्वमपि अट् प्रत्याहारे अस्ति वा न वा इति तद् एकवारं द्रष्टव्यं। परन्तु विसर्गः तु अस्ति इति ज्ञायते। अस्तु। यतोहि तत्र जिह्वामूलीयः इति तु विसर्गस्य स्थाने एव आयाति खलु। जिह्वामूलीयः उपध्मानीयः इति विसर्गस्य स्थाने आयाति खलु। सत्यं। इति कृत्वा प्रायः अट् प्रत्याहारे एव स्यात्, परन्तु अहं कन्फर्म् अग्रिमसप्ताहे करिष्यामि। अस्तु, तर्हि इदानीम् अत्र अपि अन्यः प्रश्नः अस्ति। अत्र अट्कुप्वाङ् नुम् व्यवये अपि इत्यनेन नत्वम् अस्ति वा इति प्रश्नः। समासः अस्ति न भगिनि? तत्र भूरः उरः व्यूढम् उरस् इति अस्ति किल तत्र, परन्तु द्वितीयशब्दे द्वितीयपदे एव तत्र रेपः अस्ति किल। प्रथमपदे रेपः नास्ति, अतः तत्र अट्कुप्वाङ् इत्यनेन भवति। यदि प्रथमपदे रेपः अस्ति, द्वितीयपदे समासे, तत्र भिन्नसूत्रं कार्यं करोति किल। तर्हि इदानीम् उरस् इति शब्दस्य तृतीयाविभक्तौ रूपं किम्? उरसा भवति। उरसा भवति इति, उरसा इति भवति। तर्हि इदानीं भवती किं वदति इति चेत् उरस् इति पदम् एकं पदम्, उरस् इति एव पृथक् पदं, तत्र तृतीयाविभक्तौ तत्र, परन्तु उरसा इति अस्ति खलु। कथं तत्र समानपदम् इति वदति? अत्र तु व्यूढोरस्केन इत्यत्र समानपदं नास्ति खलु। समासः अस्ति, सत्यं। तत्र सूत्रमस्ति न, तत्र
विभक्तिप्रत्ययः तत्र किमस्ति सूत्रं प्रातिपदिकान्त नुं विभक्तिषु नुं विभक्तिषु तत्र विभक्तिप्रत्ययः अस्ति इति कारणात् तत्र तस्य परिगणनं भवति अतः तत्र नत्वम् इति तत्र किञ्चित् चिन्तनं कुर्वन्तु अत्र नत्वस्य कृते प्रातिपदिकान्त नुं विभक्तिषु इत्यस्य आवश्यकता अस्ति वा अट्कुप्वाङ् नुं व्यवाये इत्यनेन एव भवितुम् अर्हति वा इति एकवारं पश्यन्तु प्रातिपदिकान्त नुम् इति नकारः अन्ते स्यात् खलु अन्ते एव प्रातिपदिकान्त नास्ति विभक्तिषु नकारः अन्ते स्यात् खलु अन्ते एव अस्ति खलु अत्र अकारः भवति खलु न अत्र अन्ते इति न खलु तत्र उदाहरणं किम् अस्ति रामान् इत्यत्र भवति वा किं रामान् वा द्वितीयविभक्ति बहुवचने न तत्र न भवति तत्र तु प्रातिपदिकान्तनुं विभक्तिषु इत्यस्य प्रसक्तिः एव नास्ति प्रातिपदिकान्तनुं विभक्तिषु इति तु समासस्य प्रसङ्गे रामान् इति तु एकमेव पदं तत्र तु वापदान्तस्य अथवा किमस्ति पदान्तस्य इत्यनेन तत्र णत्वं निषिद्धम् अस्ति खलु अत्र समासस्य प्रसङ्गः अस्ति समासस्य प्रसङ्गे विभक्तौ नकारः अस्ति चेत् तस्य नकारस्य नकारादेशः अस्तु तर्हि चिन्तनं कुर्वन्तु किञ्चित् चिन्तनीयः विषयः तत्र णत्वं केन सूत्रेण भवति अट्कुप्वाङ् नुं व्यवाये इत्यनेन भवति वा नो चेत् क्लेशः अस्ति भगिनि चिन्तयामः तत्र अस्तु तर्हि इदानीं किञ्चित् अग्रे गच्छामः इदानीं शोभा भगिनी वदतु अत्र अस्मिन् प्रसङ्गे व्यूढोरस्केन इत्यत्र कालत्रयः कः कालत्रयम् आं भगिनि तत्र व्यूढोरस्केन प्रथमं तु प्रथमे काले केवलं तत्र स्थानी अस्ति अतः अस्मिन् प्रसङ्गे व्यूढं योगः किम् उरः इति भवति चेत् तत्र केवलं व्यूढं योगः उरः इति भवति चेत् तत्र व्यूढम् इत्यस्य मकार एव स्थानी भवति यदि अलः विधिः अस्ति चेत् न केवलं मकारः स्थाने इति वा न अत्र अस्माकं प्रसङ्गे यदा वयं स्थानिवद्भावस्य चिन्तनं कुर्मः इदानीम् अत्र स्थानी कः इति चेत् स्थानी अस्ति विसर्गः यतोहि विसर्गद्वारा एव कार्यं जायमानम् अस्ति खलु अस्तु तर्हि तत्र व्यूढो किं प्राप्तवन्तः तत्र व्यूढोरस् इति प्राप्तवन्तः योगः का तत्र खलु भगिनि व्यूढोरस् केन योगः व्यूढोरस्केन इति व्यूढोरस्केन इति पदे स्थानिकः इति पृच्छति वा भगिनि न इदानीम् अस्माकं विषयः अस्ति स्थानिवद्भावः इति विषयः अस्ति स्थानिवद्भावस्य चिन्तनं यदा वयं कुर्मः तत्र कालत्रयं वर्तते खलु तत्र कालत्रयं किम् कालत्रयम् इत्युक्ते तत्र प्रथमकाले कोऽपि स्थानी भवति स्थानी द्वितीयकाले कः सः स्थानी व्यूढोरस्केन इत्यत्र वा आम् व्यूढोरस्केन इदानीं तत्र नकारः स्थानी भवेत् यतोहि तत्र नत्वस्य विषयः न भवती न अवगतवती भवत्याः भ्रमः इदानीमपि अस्ति भवती किं चिन्तयति इति चेत् यस्य नत्वस्य सूत्रम् अट्कुप्वाङ् नुं व्यवाये अपि इति अस्ति चेत् तत्र कस्य स्थाने नत्वं भवति तदेव स्थानी इति चिन्तयति भवती परन्तु मम प्रश्नः तथा नास्ति मम प्रश्नः स्थानिवद्भावस्य विषये अस्माभिः पठितं खलु अत्र कालत्रयं वर्तते प्रथमतया स्थानी कः इत्युक्ते अत्र यस्य द्वारा कार्यं भवितुम् अर्हति तदेव स्थानी खलु
सत्यम्। इदानीं तु विसर्गस्य द्वारा एव कार्यं जायमानमस्ति, अतः अत्र मूलस्थानी कः इति चेत् तत्र विसर्गः एव मूलस्थानी। अस्तु, अहं प्रश्नं न अवगतवती, तर्हि अस्तु। इत्युक्ते व्यूढोरस्केन इति विषये तत्र इदानीम् अल् विधिः इति अपि अस्माकं विषयः। तत्र अल् विधिः कुत्र अभवत् इत्युक्ते विसर्गस्य स्थाने सकारादेशः अभवत्, तदासीत् अल् विधिः। यतोहि तत्र विसर्गः अपि अल् वर्णः इति। न न न न न न एकक्षणं तत्र विसर्गः अपि अल् वर्णः इति न। अत्र पश्यतु, अत्र किञ्चित् मिश्रणं जातम्। अत्र पश्यतु, इदानीं यद् कार्यं जातम् अत्र व्यूढोरः क इत्यत्र विसर्गस्य स्थाने सकारः जातः। व्यूढोरस्केन इति प्रसङ्गे तत्र कश्चन आगत्य वदति अत्र अट्कुपाङ् नुम् व्यवाये इत्यनेन नत्वं भवति वा इति प्रश्नः। कश्चन पृच्छति व्यूढोरस्केन इति दृष्ट्वा कश्चन पृच्छति अत्र नत्वं भवति वा इति पृच्छति। तदानीम् अन्यः वदति व्यूढोरस्केन इत्यत्र सकारः अस्ति, अतः सकारः निमित्तं नास्ति नत्वस्य, अतः अत्र नत्वं न भवति इति। तदानीं तत्र प्रथमः पुरुषः वदति न न न, अत्र पूर्वं विसर्गः आसीत्, व्यूढोरः केन इति आसीत्, विसर्गः आसीत्, विसर्गस्य स्थाने सकारादेशः जातः इति कृत्वा विसर्गस्य यः धर्मः अस्ति विसर्गत्वं, तं धर्मम् अहं सकारे अध्यारोपयामि इति कृत्वा इदानीं व्यूढोरः केन इति अस्ति, अतः विसर्गः नत्वस्य निमित्तम् अस्ति, अट्प्रत्याहारे अस्ति इति कृत्वा अत्र नत्वं स्यात् इति कृत्वा व्यूढोरस्केन इति स्यात् इति कश्चन पृच्छति। तदानीं वयं किं वदामः इति चेत् अत्र इदानीं तत्र कालत्रयम् अस्माभिः प्रतिपादनीयं। तत्र प्रथमकाले अस्माकं कृते स्थानिकः, इदानीं स्थानिवद्भावस्य प्रसङ्गे एव वयं चिन्तनं कुर्मः, अन्यसूत्रस्य विषये स्थानिकः आदेशः कः इति न, केवलं स्थानिवद्भावस्य विषये। स्थानिवद्भावस्य विषये अत्र प्रथमतया स्थानिकः इति प्रश्ने विसर्गः एव स्थानी, विसर्गस्य स्थाने सकारादेशः जातः द्वितीयकाले सोपदादौ इति सूत्रेण। इदानीं तृतीयकाले विधिः अस्ति, कश्चन विधिः अस्ति अट्कुपाङ् नुम् व्यवाये अपि इत्यनेन। अट्कुपाङ् नुम् व्यवाये अपि इति सूत्रस्य निमित्तं किम् इति चेत् अट् प्रत्याहारस्य कश्चन वर्णः कार्यनिमित्तयोः मध्ये अस्ति चेदपि, इत्युक्ते रेपनकारयोः मध्ये अस्ति चेदपि णत्वं भवति इत्येव सूत्रार्थः खलु। तर्हि इदानीं व्यूढोरस्केन इत्यत्र रेपः अस्ति, अनन्तरम् अकारः अस्ति, अनन्तरं तत्र सकारः अस्ति, सकारः आदेशः अस्ति द्वितीयकाले। सकारस्य स्थाने विसर्गस्य यः धर्मः अस्ति तं धर्मं सकारे अध्यारोपयामः चेत् तदानीम् अट्प्रत्याहारस्थः वर्णः भवति इति कृत्वा तत्र अट्कुपाङ् नुम् व्यवाये अपि इत्यनेन नत्वं भवति इति कश्चन चिन्तयति। तृतीयकाले निमित्तमस्ति अट् इति, अट् प्रत्याहारस्य कश्चन वर्णः अस्ति चेदपि नत्वं भवति इति निमित्तमस्ति। तादृश अट् प्रत्याहारस्थः वर्णः स्थानिनी अस्ति, यतोहि विसर्गः स्थानिनी अस्ति, आदेशे नास्ति, आदेशे तु सकारः अस्ति, परन्तु स्थानिनी यः विसर्गत्वम् अस्ति तादृशविसर्गत्वं सकारे आदेशे अध्यारोपयितुं शक्नुमः वा न वा इति प्रश्ने सति न शक्नुमः, यतोहि विसर्गः अल् वर्णः अस्ति। अतः अट्कुपाङ् नुम् व्यवाये अपि इति सूत्रम् अल् विधिः अस्ति इति कृत्वा स्थानिवद्भावः न भवति इति वयं वदामः। अस्तु, इदानीं वदतु कालत्रयं किम्? अस्तु, तर्हि तत्र स्थानी इति इत्युक्ते तत्र भगिनी सकारः एव स्थानिवत् भवति, सकारः स्थानी भवति खलु। स्थानिवद्भावे यत्र विसर्गस्य
गुणस्य अध्यारोपं कर्तुम् इच्छामः तत्र तु सकारः स्थानी भवति। न न न, सकारः स्थाने न भवति। सकारः आदेशः अस्ति, विसर्गस्य स्थाने आगतः अस्ति, अतः सकारः आदेशः अस्ति। मूलस्थाने अस्ति विसर्गः, तस्य स्थाने आदेशः आगतः सकारः। इदानीं तु सकारः एव अस्ति, न तु विसर्गः। सकारः आगतः खलु, आदेशः आगतः। इदानीं तृतीयकाले विधिः अस्ति, तत्र विधिसूत्रं भवति वा न वा इति प्रश्ने सति तदानीं वयं तत्र तृतीयकाले अट्कुप् वाङ् नुम् व्यवायेपि इति विधिसूत्रं भवति, तस्य कार्यं भवति वा इति चेत् न भवति। तर्हि तत्र तदस्ति तृतीयकालः। तस्मात् पूर्वम् आदेशः अभवत् यत्र सकारः विसर्गस्य स्थाने अभवत्, तदासीत् द्वितीयकालः। तर्हि तत्र प्रथमकाले तत्र स्थाने आसीत् विसर्गः, तथा अस्ति वा? सम्यक् वा? तर्हि तत्र प्रथमकाले स्थाने अस्ति विसर्गः, द्वितीयकाले आदेशः सकारः, तदासीत् किं तत्र प्रथमसूत्रं तत्र भवति द्वितीयकाले इति उक्तं। तर्हि तत्र विसर्जनीयस्य सः इत्यनेन तदासीत् प्रथमसूत्रस्य विधिः। न, विसर्जनीयस्य सः न, तत्र क्षम्यतां, तत्र सोपदादौ इति, क्षम्यतां, सोपदादौ इत्यनेन तत्र सकारादेशः भवति विसर्गस्य स्थाने, तदासीत् द्वितीयकालः। अपि च आदेशः तत्र किं सकारः एतेन सूत्रेण। तर्हि तदासीत् प्रथमसूत्रम् अस्मिन् त्रिषु कालेषु। द्वितीयसूत्रम् अस्ति अथवा प्रसक्तिः अस्ति अट्कुप् वाङ् नुम् व्यवायेपि इत्यनेन। व्यवाये अट् कुप् प्रत्याहारस्थवर्णाः सन्ति चेत् अट् कुप् वाङ् आङ् नुम् अपि सन्ति चेत् अपि णत्वं भवति वा इति सूत्रस्य प्रसक्तिः अस्ति। कार्यं भवति वा इति चेत् न भवति, यतोहि तत्र इदानीं तृतीयकाले विधिसूत्रं, तस्य कस्य सूत्रस्य विधिः तत्र भवेत् वा न भवेत्, तत्र स्थानिवत् भावः इत्यनेन सूत्रस्य निषेधः भवेत्। अतः तत्र अट्कुप् वाङ् नुम् व्यवायेपि इति विधिसूत्रस्य निषेधः करणीयं स्थानिवत् किं स्थानिवत् आदेशो अनल् विधौ इति सूत्रेण। तर्हि तदस्ति तृतीयकालः। समीचीनं। तृतीयकाले सत्यम् अट्कुप् वाङ् नुम् व्यवाये अपि इति सूत्रम् अल् विधिः अस्ति, यतोहि तस्य प्रवर्तनार्थं स्थानिनीयः विसर्गः अस्ति, सः विसर्गः आदेशे अध्यारोपयितुं शक्नुमः वा न वा इति प्रश्नः। तदानीं विसर्गः अल् वर्णः अस्ति, अतः अध्यारोपयितुं न शक्नुमः इति कार्यं न भवति तत्र इति। आम् आं, समीचीनं समीचीनं समीचीनम्। अस्तु, इति इत्युक्ते न भवती समापयतु, अनन्तरं पृच्छामि। इत्युक्ते अत्र स्थानिकः आदेशः कः इति बहु क्लेशः नास्ति। तृतीयकाले सूत्रस्य प्रवर्तनार्थं किम् अपेक्षितम् इति द्रष्टव्यं, तावदेव। तृतीयकाले सूत्रस्य प्रवर्तनार्थं किम् अपेक्षितम् इति वयं पश्यामः चेत् सूत्रस्य प्रवर्तनार्थं विसर्गम् अपेक्षितमस्ति। विसर्गः अपेक्षितः अस्ति। तादृशविसर्गः स्थानिनी अस्ति, परन्तु आदेशे नास्ति, अतः तदेव स्थानी। यद् अपेक्षितं तदेव स्थानी। अट्कुप् वाङ् नुम् व्यवाये सूत्रस्य प्रवर्तनार्थं किम् अपेक्षितं? विसर्गः अपेक्षितः। तादृशविसर्गः इदानीं साक्षात् मम पुरतः नास्ति, यतोहि व्यूढो रस्केन इति अस्ति, परन्तु तादृशविसर्गः तु पूर्वमासीत् खलु। पूर्वमासीत् इत्युक्ते किञ्चित् विस्मृतं तत्र। अस्तु, तृतीयकाले यः विधिः अस्माभिः इष्यते तस्य निमित्तं किम् इति स्थाने भवति सर्वत्र। आम्, तस्य निमित्तं किम्? अल्वर्णः अस्ति वा? तादृश अल्वर्णः स्थानिनी अस्ति वा? तावदेव। आम् आम्, अस्तु अस्तु। तादृश अल्वर्णः स्थानिनी अस्ति चेत् साक्षात् अल्विधिः, तावदेव, अन्यत् किमपि न अपेक्षितम्। अवगतम्। विजयलक्ष्मी भगिनी वदतु। आं भगिनी, अत्र वंशी भगिन्या उक्तं खलु
समासः अस्ति, अतः अस्य सूत्रस्य अत्र प्रसक्तिरेव नास्ति इति। परन्तु समासः तु अन्यस्थले अस्ति खलु, व्यूढम् उरः यस्य, तत्र समासः अस्ति। बहुव्रीहिसमासात् परं कप् प्रत्ययः विधीयते। अत्र समासः प्लस् कप् प्रत्ययः योजनेन तत्र तु प्रातिपदिकमेव अस्ति खलु। प्रातिपदिकम् अस्ति चेदपि तत्र पदद्वयं नास्ति वा? इत्युक्ते अखण्डं पदम् इत्युक्ते किं? यस्य पृथक्करणं न शक्यते तदेव अखण्डं पदं खलु। व्यूढोरस्केन इति अखण्डं पदं वा? नास्ति। अतः समानपदम् इत्यस्य अर्थः कः इत्येव प्रश्नः। समानपदम् इत्युक्ते अखण्डं पदं खलु, यस्य विभजनं न शक्यते। रामेण इत्यत्रापि अट्कुप् वाङ्नुं व्यवाये अपि इत्येव आयाति। रामेण इत्यपि राम इत्यपि अखण्डं पदं वा? तत्रापि अखण्डं पदं रम् धातोः घञ् प्रत्ययः सर्वम् अस्ति खलु। परन्तु पदद्वयं नास्ति खलु, एकमेव पदं खलु। धातुः भवतु गै प्रत्ययः भवतु सर्वं भवतु, परन्तु एकं पदमस्ति वा अथवा पदद्वयमस्ति वा? एकं पदम्। एकं पदमस्ति चेत् समानपदम्। एकस्मिन्नेव पदं तु सर्वत्र तत्र मूलप्रकृतिः अस्ति, प्रत्ययः अस्ति, तत्र क्लेशः नास्ति। तथापि एकमेव पदं। परन्तु यत्र पदद्वयं वर्तते, व्यूढमिति भिन्नं पदम्, उरः इति भिन्नं पदं, तर्हि तयोः योजनेन समासः जातः। तर्हि अत्र अट्कुपाङ् व्यवायेपि इत्यस्य प्रसक्तिः अस्ति वा न वा इति प्रश्नः। अस्तु, समीचीनम्। अस्तु, इदानीम् अत्र अवगतं खलु अलाविधिः इति? अत्र कोऽपि प्रश्नः अस्ति वा? अलाविधिः न अवगतं चेत् पुनः वक्ष्यामि, परन्तु अत्र मूलसिद्धान्तः अस्ति, न अवगम्यते चेत् वदन्तु। भगिनि, इदानीम् अल्विधिः इति अत्र अस्ति, तदर्थं कार्यं न जायते इति अवगतवती। अत्र तृतीया विभक्तेः किञ्चित् इतोपि वदति वा भगिनि? किमर्थम् अलाविधिः इति अत्र उक्तम् इति पुनरेकवारं वदति वा भगिनि कृपया? अस्तु अस्तु, समीचीनं। तर्हि अलाविधिः इत्युक्ते तत्र अत्र अल् वर्णः कः? अत्र अस्माकं समासस्य प्रसङ्गे अल् विधिः इति अत्र सर्वत्र वयं वदामः। तत्र अल् इत्युक्ते अल् वर्णः कः इति अत्र अस्माकं पुरतः व्यूढोरस्केन इत्यत्र बहवः अल् वर्णाः सन्ति। तर्हि एतेषु अल् वर्णेषु कः वर्णः विवक्षितः अस्ति अलाविधिः इत्यत्र, अथवा अल् विधिः, अलः विधिः, सर्वत्र अल् इत्यनेन कः विवक्षितः? विसर्गः वा? इत्युक्ते स्थानिनि यः वर्णः अस्ति तमेव अत्र सः एव विवक्षितः अस्ति, विसर्गः एव विवक्षितः अस्ति अत्र। इत्युक्ते प्रथमतया ऐडेण्टिफै अस्माभिः करणीयं स्थानी कः इति। तत्र स्थानिनि यः अल् वर्णः अस्ति, यस्य द्वारा कार्यं जायमानमस्ति, यस्य द्वारा कार्यं णत्वकार्यं जायमानम् अस्ति, तर्हि विसर्गः एव अत्र स्थानी अस्ति, विसर्गः एव अल् वर्णः अस्ति। इदानीम् अलाविधिः इति वयं वदामः चेत् विसर्गस्य द्वारा कार्यं जायमानम् अस्ति। विसर्गस्य द्वारा इत्युक्ते विसर्गस्य साक्षात् पूर्वं नास्ति। विसर्गस्य साक्षात् पूर्वं कः वर्णः अस्ति? रेफः। विसर्गसाक्षात् पूर्वं रेफः वा अकारः वा? अकारः, क्षम्यताम्। अकारः अस्ति। अकारे कार्यं नास्ति खलु, अकारस्य स्थाने कार्यं नास्ति खलु। अट्कुपाङ् व्यवाये इत्यनेन अकारस्य स्थाने कार्यं नास्ति। विसर्गस्य अनन्तरं कः वर्णः अस्ति? ककारः। ककारस्य स्थाने कार्यं नास्ति खलु, अत्र नास्ति। णत्वकार्यं ककारस्य स्थाने नास्ति। विसर्गस्य स्थाने कार्यम् अस्ति वा णत्वकार्यं? नास्ति। अतः अत्र अलः विधिः नास्ति, पञ्चमी तत्पुरुषः नास्ति, अलः विधिः षष्ठी तत्पुरुषः नास्ति, पञ्चमी तत्पुरुषः नास्ति, यतोहि विसर्गात् पूर्वम् अकारस्य स्थाने कार्यं नास्ति,
षष्ठी तत्पुरुषः नास्ति यतोहि विसर्गस्य स्थाने कार्यं नास्ति, णत्वकार्यं नास्ति। अनन्तरं सप्तमी तत्पुरुषः नास्ति यतोहि विसर्गस्य अनन्तरं ककारस्य स्थाने कार्यं नास्ति, णत्वकार्यं तु ककारस्य स्थाने नास्ति। अतः अत्र अलाविधिः इति यद् वदामः अत्र साक्षात् पूर्वं नास्ति, परं नास्ति, साक्षात् स्थाने अपि नास्ति, परन्तु कथञ्चित् दूरं विसर्गात् किञ्चित् दूरमस्ति, ककारः एकारः अनन्तरं नकारः किञ्चित् दूरमस्ति इति कृत्वा अलाविधिः। अस्तु भगिनि। विसर्गस्य स्थाने अपि कार्यं नास्ति, पूर्वमपि नास्ति, परमपि नास्ति, किन्तु णत्वं तु किञ्चित् अनन्तरं केभ्यः वर्णेभ्यः अनन्तरं कार्यं जातम् इति कारणात् अत्र अलाविधिः तृतीया विभक्तिः समास अर्थः समीचीनम् उचितम् इति यतोहि तस्य द्वारा जायमानम् अस्ति कार्यं, यतोहि स्थाने नास्ति, पूर्वं नास्ति, परं नास्ति, परन्तु कथञ्चित् तस्य द्वारा जायमानम् अस्ति कार्यं खलु। किन्तु आं भगिनि, अत्र प्रथमं तु व्यूढो रस् इत्यत्र सकारस्य ऋत्वं, ऋत्वस्य विसर्गः, ततः परं विसर्गस्य पुनः सकारादेशः यथा जातम् अत्कुप्वाङ्नुं व्यवायेपि इति यथा सूत्रम् आयाति तत्र वयं विसर्गः स्थानी इति रूपेण स्वीक्रियते, किन्तु ततः पूर्वं ततः पूर्वं यत्किमपि भवतु नाम तत्र अवधानम्। इदानीम् अस्माकं मनसि प्रश्नः भवति, किमर्थम् अस्माभिः विसर्गात् अस्माभिः आरम्भं किमर्थम् अस्माभिः आरम्भः कृतः इति प्रश्नः अस्ति खलु। किमर्थं विसर्गात् अस्माभिः आरम्भः कृतः इति चेत् अट्कुप्पाङ् न्युं गवाये अपि इति सूत्रस्य प्रवर्तनार्थं विसर्गः अपेक्षितः इति कृत्वा विसर्गात् आरम्भः। इत्युक्ते तृतीयकाले यत् विधिसूत्रम् अस्ति तत्र निमित्तं यद् अपेक्षितम् अस्ति सूत्रस्य प्रवर्तनार्थं तद्निमित्तं कुत्र अस्ति, यस्मिन् सोपाने अस्ति तदेव अस्माकं स्थाने, ततः पूर्वम् अस्माभिः न गम्यते। विसर्गात् पूर्वं ऋत्वविसर्गौ ऋत्वं वा यत्किमपि भवतु नाम तत्र अस्माकम् अवधानं नास्ति। तत्र यत्किमपि सूत्रं भवतु, कप्रत्ययः भवतु, आद्गुणः भवतु, यत्किमपि भवतु नाम तत्र अस्माकम् अवधानं नास्ति। अस्माकम् अवधानं कस्मिन् सोपाने इत्युक्ते अत्र तृतीयकाले यद् विधिसूत्रम् अस्ति तत्र निमित्तं किम् अपेक्षितम् अस्ति, तादृशनिमित्तं स्थानिनि अस्ति परन्तु आदेशे नास्ति, तत् कुत्र अस्ति तादृशम्। इत्युक्ते अट्कुप्वाङ् नुं व्यवाये अपि इत्यस्य प्रवर्तनार्थं विसर्गः अपेक्षितः, तादृशविसर्गः तु व्यूढो रः क इति सोपाने एव अस्ति, अतः तदेव अस्माकं स्थानि। अस्तु भगिनि, धन्यवादः। इत्युक्ते किञ्चित् सूक्ष्मदृष्टिः अपेक्षितः अस्ति। अत्र बहूनि सूत्राणि सन्ति, इफ् यु गेट् लास्ट् इन् द सूत्रस् तदानीं तत्र सर्वं भ्रमः एव भवति। परन्तु अत्र अस्माकं विधिसूत्रं किम् इति वयम् अवगच्छामः चेत् तत्र विधिसूत्रस्य प्रवर्तनार्थं किम् अपेक्षितम् इति वयं पश्यामः चेत् अत्र रेपः अस्ति निमित्तम्, एकं निमित्तं तु साक्षात् अस्माकं पुरतः अस्ति। व्यूढो रस्केन इत्यत्र रेपः तु साक्षात् अस्ति, एकं निमित्तं तु पूरितं, परन्तु रेपात् अनन्तरं मध्ये अन्ये वर्णाः सन्ति, सकारः, ककारः, आकारः इति एकारः इति ककारः, एकारः इति वर्णाः सन्ति। तर्हि साक्षात् तु णत्वं न भवितुम् अर्हति, यतोहि सकारः व्यवधानमस्ति, तर्हि न भवितुमर्हति। तर्हि इदानीं वयं पश्यामः, पूर्वं तु विसर्गः आसीत् तदनन्तरमेव सकारः आगतः, तर्हि विसर्गः तु अट्प्रत्याहारे अस्ति खलु, अतः णत्वं भवति वा, अत्र विसर्गः अत्र अस्ति खलु, तदेव स्थानी अस्ति खलु इति यदा वयं चिन्तयामः तदानीं विसर्गः एव स्थानी इति अवगम्यते खलु। इति तत्र सूक्ष्मदृष्टिः अपेक्षिता। अस्तु, अग्रे अलः विधिः पञ्चमी तत्पुरुषः इति वयं पश्यामः। तत्र अस्तु, विजयलक्ष्मी भगिनी पठतु। आं भगिनि। अलो विधिः पञ्चमी तत्पुरुषः
परकार्यस्य दृष्टान्तः स्थानीभूतात् अलः परं कार्यं विधीयमानम् इति चेत् आदेशे स्थानिवद्भावो न भवति। यथा दिव् शब्दः ततः सुप्रत्ययः, तत्र दिव् औत् इत्यनेन दिव् शब्दस्य वकारस्य औत् आदेशः भवति सु इति प्रत्यये परे। अतः दि योगः वकारस्य स्थाने औ तकारः अपगच्छति, हलन्त्यं तस्य लोपः। अनन्तरं सुप्रत्ययस्य सकारः, अत्र इको यणचि इति सूत्रेण दकारात् अनन्तरम् इकारः अस्ति, अतः इ औ इत्यनयोः इको यणचि इत्यनेन द्यौ इति इकारस्य या भवति, द्यौ योगः स, औ इत्यस्मिन् वकारस्य स्थानीयवद्भावं कृत्वा हल् ज्ञाभ्यो दीर्घात् सुतिश्च पृक्तं हल् इत्यनेन सकारस्य लोपः स्यात्। वकारः स्थानी, तस्य निमित्तत्वात् सकारलोपः अलः विधिः अस्ति चेत् स्थानिवद्भावः न भवति, अतः द्यौः इति पदम्। अत्र पञ्चमी विभक्तेः अर्थः स्वीकृत्य अलः विधिः अत्र एक्साम्पल् किम् उदाहरणं दीयते। पञ्चमी विभक्ति भवति चेत् परकार्यं भवति। अत्र किं भवति, दिव् इति शब्दः अस्ति, तस्य प्रथमाविभक्तेः एकवचनस्य दिव् योगः सु इति प्रत्ययः भवति। अत्र दिव् औत् इति सूत्रं कार्यं करोति। किं भवति इत्युक्ते वकारस्य स्थाने औकारादेशः भवति, अतः दि औ योगः स इति भवति। दि औ इत्यत्र इको एणचि इति सूत्रेण द्व इति भवति। द्व योगः औ, द्व इति किमर्थम्? इको एणचि इत्यनेन किं भवति? इको सारी इकारस्य स्थाने यकारः आयाति, अतः द्य इति भवति। द्य योगः औ, द्यौ इति स्थिते अनन्तरं सकारः अस्ति। अत्र सकारः अपृक्त सकारः अस्ति, अतः अत्र हल् ज्ञाभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सकारस्य लोपः स्यात्। द्यौ योगः स इत्यत्र साक्षात् हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यस्य प्रसक्तिः अस्ति वा? द्यौ योगः स इत्यत्र सकारः अपृक्त सकारः अस्ति। द्यौ वकारस्य स्थानिवद्भावः कृत्वा न तु अस्ति, परन्तु द्यौ इत्यत्र साक्षात् तु नास्ति खलु? द्यौ इत्यत्र साक्षात् तु नास्ति। हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रं पठित्वा अत्र वदतु। हल् ज्ञाभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रं किं वदति इत्युक्ते हलन्तात् दीर्घ ज्ञन्तात् दीर्घ आबन्तात् च सु ति सि इत्येषाम् अपृक्तसम्यकस्य हलः लोपः भवति। अनेन प्रथमाविभक्तौ सु इत्यस्य सकारस्य सकारस्य लोपः, लङि प्रथमपुरुषे त इत्यस्य लोपः
मध्यमपुरुषे स लोपश्च हल् च ङी च आप् च एतेषाम् इतरेतरद्वन्द्वः कृत्वा हल् ञापः तेभ्यः हल् ञाभ्यः सुश्च तीश्च सीश्च तेषां समाहारद्वन्द्वः सुतिसि सुतिसिनः अपृक्तं सुतिस्य प्रपृक्तम् इति भवति। हल् ञाभ्यः पञ्चम्यन्तं दीर्घात् पञ्चम्यन्तं सुतिस्य पृक्तं प्रथमान्तं हल् प्रथमान्तम् अनेकपदं सूत्रमिदं लोपो व्योर्वलि इत्यस्मात् लोपः इत्यस्य अनुवृत्तिः अत्र कर्मणि प्रयोगे लुप्यते इति रूपविकारः लुप्यते इत्यत्र अस्तु अनुवृत्तिसहितसूत्रं दीर्घात् हल् ञाभ्यः सुतिसि अपृक्तं हल् लुप्यते। अत्र अनेकपदं सूत्रमस्ति हल् ञाभ्यो दीर्घात् सुतिस्य पृक्तं हल् अत्र हलन्तात् अनन्तरं दीर्घ ञन्तात् दीर्घ आबन्तात् एतेषां परे यदि सुप्रत्ययः ति प्रत्ययः अपि च सि इति एतेषां मध्ये यदि एकपि प्रत्ययः आयाति तदा किं भवति एतेषां तु अपृक्तसंज्ञकः इति वदामः यतोहि अत्र सुप्रत्ययस्य उकारः अपगच्छति स इत्येव तिष्ठति अपि च लङ् लकारे ति इत्यस्य इकारः अपगच्छति केवलं त इति एव भवति तत्र अपि च मध्यमपुरुषे लङ् लकारे सि इत्यस्य केवलं स इति एव अवशिष्यते एतेषां लोपः भवति कदा भवति हलन्तात् परे दीर्घज्ञन्तात् परे अपि च दीर्घ आबन्तात् परे भवति चेत् कथं निष्पद्यते इति चेत् हल् च ङी च आप् च एतेषाम् कृत्वा हल् ञाप् इति लभ्यते तेभ्यः इति हल् ञाभ्यः इति भवति सुश्च तीश्च सीश्च इति समाहारद्वन्द्व कृत्वा सुतिसिनः अपृक्तं सुतिस्य पृक्तं सुतिस्य पृक्तं करेक्ट् अत्र हल् ञाभ्यः पञ्चम्यन्तं दीर्घात् इत्यपि पञ्चम्यन्तं सुतिस्य पृक्तम् इति प्रथमान्तम् अनेकपदं सूत्रं लोपो व्योर्वलि इत्यस्मात् लोपः इत्यस्य अनुवृत्ति भवति अत्र कर्मणि प्रयोगे लुप्यते इति वर्णविकारः भवति लुप्यते इति रूपं स्वीक्रियते अतः सूत्रम् अनुवृत्तिसहितसूत्रं दीर्घात् हल् ञाभ्यो सुतिसि अपृक्तं हल् लुप्यते इति सूत्रार्थः अत्र उपरि दिव औत् इत्यत्र एकक्षणं भगिनि एकक्षणं सम्यक् बहु सम्यक् अस्ति अत्र हल्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रार्थः अवगतः वा सर्वैः भवती तु अवगतवती भवती तु जानाति अत्र किम् उमा भगिनी अवगतवती वा किं सूर्यकुमारी भगिनी न श्रूयते अवगतवती वा न भगिनि अस्तु अस्तु तर्हि अत्र हल्याभ्यो दीर्घ अहमपि न अवगतवानि परन्तु अहं न अपठत् परन्तु केवल सुतिषि सम्बन्धे प्रश्न एकक्षणम् अहं वदामि
अत्र हल्न्याप्तो दीर्घसुतिस्य पृक्तं हल् इत्यनेन अस्य कार्यं तु तिङन्त प्रक्रियायामपि भवति सुबन्तप्रक्रियायामपि भवति तिङन्तप्रक्रियायामपि भवति सुबन्तप्रक्रियायां भवति तिङन्तप्रक्रियायां तु हलन्तधातुः अस्ति चेत् तदानीं तत्र तिङ् प्रत्ययः यः अपृक्तसंज्ञकः इत्युक्ते यत्र एकः एव अल् वर्णः अस्ति यत्र यस्मिन् प्रत्यये एकः एव अल् वर्णः अस्ति तस्य अपृक्तसंज्ञा भवति प्रत्ययस्य अपृक्तसंज्ञा भवति इदानीं लङ् लकारे प्रथमपुरुषे तकारः इति प्रत्ययः अस्ति खलु लङ् लकारे अपठत् इत्यत्र तकारः इति प्रत्ययः सः प्रत्ययः अपृक्तसंज्ञकः अस्ति एकः एव अल् वर्णः अस्ति एवं लङ् लकारे मध्यमपुरुषे तकारः अपटः इत्यत्र सकारः अपृक्तसंज्ञकः तत्र संज्ञा वर्तते तर्हि हलन्तधातुः अस्ति चेत् अपृक्तसंज्ञकप्रत्ययस्य लोपः भवति टीसी लङ् लकारे प्रथमपुरुषे मध्यमपुरुषे प्रत्ययस्य लोपः भवति इति एकं कार्यं द्वितीयं कार्यमस्ति यत्र तत्र स्त्रीलिङ्गे दीर्घ नीप् नीष् नीङ् इति प्रत्ययः अस्ति खलु स्त्रीलिङ्गे यथा तत्र किमस्ति नदी इति वयं वदामः चेत् दीर्घ ईकारान्तप्रातिपदिकं यत्र अस्ति तस्य अनन्तरं सु इति प्रत्ययः प्रथमभक्तौ एकवचने सु इति प्रत्ययः अस्ति चेत् सु इति प्रत्ययस्य लोपः भवति नदीयोगः सु नदी इति रूपं सुप्रत्ययस्य लोपः एवं दीर्घ आबन्तात् यत्र दीर्घ आकारान्तप्रातिपदिकम् अस्ति तत्र यथा रमायोगः सु इति वयं वदामः चेत् सु इति प्रत्ययस्य लोपः भवति यतोहि सु इति अपृक्तसंज्ञकः अस्ति नदीयोगः सु इत्यत्रापि सु इति प्रत्ययः अपृक्तसंज्ञकः यतोहि तत्र उकारः इत्संज्ञकः सकारः एव अवशिष्यते सकारः एकः एव अल् वर्णः इति कृत्वा तस्य अपृक्तसंज्ञा अस्ति अतः सुप्रत्ययस्य लोपः भवति इति अत्र कार्यमस्ति अतः हलन्तप्रातिपदिकम् अस्ति चेदपि सुप्रत्ययस्य लोपः भवति हलन्तप्रातिपदिकं वा भवतु दीर्घ आकारान्तप्रातिपदिकं वा भवतु दीर्घ ईकारान्तप्रातिपदिकं वा भवतु अपृक्तसंज्ञकप्रत्ययस्य लोपः भवति इदानीं तत्र दिव् इत्यस्य विषये विजयलक्ष्मी भगिनी धन्यवादः इदानीं तत्र किम् उषा भगिनी अत्र दिव् इत्यत्र वदतु किम् अस्ति इति समीचीनम् उषा भगिनी अस्ति वा अस्तु भगिनि आं भगिनि श्रूयते वा आमां श्रूयते एकनिमिषं भगिनि मम अन्य क्लेशः वा अस्तु भगिनि no भगिनि मम I was hearing another class long time ago that is still on अस्तु भगिनि ओके क्षम्यताम् एकनिमिषं भगिनि तर्हि तत्र भगिनि नो दिव् योगः दिव् शब्दः दिव् योगः सु इति कृते प्रथमं दिव औत् इति आदेशसूत्रं वदति वकारस्य स्थाने औ इति आदेशः सो प्रथमकाले दिव औत् इत्यनेन वकारः इति स्थानिनि औ इति आदेशः भवति द्वितीयकाले औ इति आदेशः भवति सो वकारस्य स्थाने औ इति आदेशः अनन्तरं द्यौ इति इको एणचि वर्णकार्यं भवितुमर्हति ईवन् न भवति चेदपि हल्ङ्याभ्यो दीर्घात् सुतिस्य पृष्ठं हल् इति विधिसूत्रं कार्यं कर्तुम् आगच्छति विधिसूत्रस्य निमित्तं हल् परः अपृक्तसंज्ञा अस्ति चेत् अपि च हल् परः अपि च दीर्घ आबन्तात् आर् दीर्घ ङीयन्तात् इति कृते अपि परः
अपृक्तवर्णः अस्ति चेत् तत् लोपः भवितुम् अर्हति इति हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति विधिसूत्रं कार्यं कर्तुम् आगच्छति। परन्तु हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति विधिसूत्रस्य कृते निमित्तम् अस्ति हल् वर्णः। हल् वर्णः अस्ति चेत् परः संज्ञकवर्णः अस्ति चेत् तत् अपृक्तसंज्ञः लोपः भवति। अत्र वकारः स्थानिनि औ इति आदेशस्य अनन्तरं विधिसूत्रं कार्यं कर्तुम् आगच्छति। तत् विधिसूत्रस्य प्रवर्तनं शक्यते वा इति स्थानिवत् आदेश अनल्विधौ इति परिभाषासूत्रं निर्णयति। वकारस्य स्थाने औ इति अत्र आदेशः भवति। वकारः अस्ति चेत् एव हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति कार्यं कर्तुं शक्नोति। परन्तु वकारस्य स्थाने अस्माकम् आदेशसूत्रं भवति दिव औत् इत्यनेन औ इति। किमर्थं वकारः अस्ति चेदेव हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् कार्यं करोति? बिकास् यतोहि वकारः इति हलन्त हल् इति हल् वर्णम् आश्रित्य विधिः अस्ति हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति। वकारः हल् वर्णः अस्ति चेत् एव सकारलोपः भवितुम् अर्हति। परन्तु वयं दिव औत् इत्यनेन औ इति आदेशः स्थानिनी कृतेः आदेशः भवति दियोगः औ इति स्थिते। औ इति वकारस्य स्थाने आगच्छति इत्यनेन हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति कार्यं कर्तुं शक्यते वा इति चेत् स्थानिवत् आदेश अनल्विधौ इति सूत्रं वदति न। यतोहि हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति सूत्रस्य निमित्तं अल्वर्णम् आश्रित्य कार्यं भवति। अत्र अल्वर्णम् आश्रित्य अल्वर्णम् इति वकार अस्ति चेत् एव हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति कार्यं कर्तुं शक्नोति इति स्थानिवत् आदेश अनल्विधौ वदति। सो स्थानिवद् भावं नास्ति तत् इति स्थानिवद् आदेश अनल्विधौ इति सूत्रं वदति। अनल्विधौ इति पदेन अल्विधिः अस्ति चेत् स्थानिवद् भावं नास्ति। अत्र वकारः इति निमित्तम् अस्ति इत्यनेन औकारः आदेशः जायते इति कृते औकारः इति सकारस्य औकारः इति वकारस्य अल्वर्णं स्वीकर्तुं न शक्यते। तत् गुणं तत् धर्म हल् इति धर्मः न स्वीकर्तुं शक्यते औ इति आदेशेन। तथा हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति सूत्रं न कार्यं कर्तुं शक्यते इति स्थानिवत् आदेश अनल्विधौ इति सूत्रं भातते। समीचीनं। तर्हि इदानीं तत्र किम् अत्र सूर्यकुमारी भगिनी वदतु कालत्रयं किम्? प्रथमकालं स्थानी भवति। स्थानी तत्र वकारस्थानी अस्ति। द्वितीयकालम् आदेशः भवति। वो आदेशः भवति। क्षम्यताम् औ आदेशः भवति। तृतीयकाले विधि सकारलोपः भवति। विधिसूत्रं किं? तृतीयकाले विधिसूत्रं तृतीयकाले विधिसूत्रं हलङ्ग्याभ्यो दीर्घात् श्रुति स्यात् अपृक्तं हल्। तत्र औ हल् विधिः अस्ति। हल् परे एव तत् कार्यं भवति। तत्र औ अस्ति।
न अत्र हल्न्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इति सूत्रम् अल् विधिः अस्ति वा न वा? हल् विधिः अस्ति। कथम् अस्ति? हलङ्गात् नीप् आप् दीर्घात् परः सूति सी अपृक्तसंज्ञा अस्ति चेत् अत्र किम् अस्ति? अत्र हल्न्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इत्यस्य निमित्तानि कानि अस्मिन् प्रसङ्गे? वकारः इति हलन्तम् अस्ति, हलन्तं प्रातिपदिकम्। आम्। अनन्तरं दीर्घात् दीर्घ हल्वर्ण अस्ति अपि न, अत्र नास्ति भगिनि। अत्र अस्माकम् उदाहरणे तु दिव् इत्येव अस्ति खलु, तत्र केवलं हलन्तप्रातिपदिकं। हल्वर्णस्थाने औकार आदेशः भवति, वकारः न इदानीं न एकक्षणं हल्न्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इत्यस्य निमित्तानि एकं भवति उक्तवती। वकारः इति हलन्तं प्रातिपदिकम् अस्ति, तद् निमित्तमस्ति। अन्यत् किम् अपेक्षितमस्ति हल्न्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इत्यस्य कार्यार्थं? सकार पर अस्ति चेत् अपर सु इति प्रत्ययः अपेक्षितः, अपृक्तसंज्ञकप्रत्ययः खलु। अपृक्तसंज्ञप्रत्ययः इत्युक्ते तत्र निमित्तद्वयम् अस्ति, हलन्तप्रातिपदिकम् अपि च सु इति प्रत्ययः इति निमित्तद्वयम् अपेक्षितम्। अत्र द्यौ योगः स इति स्थितिः अस्ति अस्माकं पुरतः, द्यौ योगः स इति स्थितिः। अत्र अस्यां स्थित्यां किम् अत्र निमित्तद्वयम् उक्तं, तत्र अनयोः मध्ये किम् अस्ति अत्र, अथवा द्वयमपि अस्ति वा? द्यौ योगः स इत्यत्र तत्र औ अस्ति, निमित्तद्वयं पूरितं वा न वा? न पूरितं, हलन्तं नास्ति। पूरितं, किं पूरितं? अच्वर्णः अस्ति भगिनि प्रातिपदिकान्ते। अच्वर्णः अस्ति इति तत् हलन्तप्रातिपदिकम् इति निमित्तं न पूरितं, परन्तु अपृक्तसंज्ञकप्रत्ययः अस्ति इति तु पूरितं खलु। भगिनि, तर्हि इदानीं द्यौयोगः स इत्यत्र पश्यन्तु, अत्र एकं निमित्तं न पूरितं। हल्न्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इत्यत्र एकं निमित्तम् अस्ति, हलन्तप्रातिपदिकं, तद् न पूरितं। तत् कुत्र अस्ति? अल्वर्ण वकारे अस्ति। इत्युक्ते द्यौयोगः स इत्यस्मात् पूर्वं या स्थितिः अस्ति दिव्योगः सु, तत्र दिव् इत्यत्र वकारः इति वकारान्तम् अङ्गं, तत्तु एकं निमित्तमस्ति। हल्न्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इत्यत्र हलन्तप्रातिपदिकम् इति निमित्तं, तादृशनिमित्तं तु स्थानिनी अस्ति। तर्हि अत्र स्थानी कः इति चेत् वकारः स्थानी अस्ति, वकारः स्थानी अस्ति। तस्य स्थाने आदेशः कः? औ आदेशः भवति, औ आदेशः। तर्हि इदानीं वकारान्तत्वम् औकारे अध्यारोपयितुं शक्यते वा न वा? न। किमर्थम्? अल् विधि अस्ति तत्र, अनल् विधौ निषेधकम् अस्ति, तत्कारणेन अलन्तप्रातिपदिकं नास्ति। समीचीनं, सम्यक्। इति कृत्वा अध्यारोपयितुं न शक्यते। सम्यक्, सुलोपः न शक्यते इति कृत्वा तत्र द्यौयोगः स इत्यत्र रूपं भवति, किं भवति रूपं? द्यौः भवति। सम्यक्, द्यौः इति भवति। सर्वैः बुद्धं वा? दिव् सु इत्यत्र किमर्थं न भवितुमर्हति? दिव्सु इत्यत्र किं न भवितुमर्हति? हल्न्याभ्यो दीर्घश्रुतिस्य पृक्तं हल्। उत्तमः प्रश्नः। इदानीं तत्र बलाबलचिन्तनं करणीयं। तर्हि इदानीं तत्र बलाबलचिन्तनं शुभदा भगिनी करोतु। दिव्योगः सु इत्यत्र किं किं सूत्रं प्रसक्तं? नमस्कारः भगिनी। तत्र दिव्योगः सु, दिव् इति हलन्तं प्रातिपदिकं,
दिव् योगः सु अत्र सूत्रद्वयं प्रसक्तः दिव् योगः सु अत्र प्रथमं तु दिव औत् इत्यनेन दिव् इत्यस्य वकारस्य औत् इति आदेशः तत्तु सप्तमे अध्याये प्रथमे पादे 7184 इति अस्ति। अन्यत् सूत्रमस्ति हल्याभ्यो दीर्घात् श्रुतिस्य वृत्तं हल् तदपि सपादस्थसूत्रं। तर्हि अनयोः मध्ये किं सूत्रम् अत्र प्रसक्तं भवेत् इति विचार्यं। तर्हि दिव औत् इति परसूत्रं हल्याभ्यो इति पूर्वसूत्रं। विप्रतिषेधे परं कार्यम् इत्यनेन परसूत्रस्य प्रसक्तिः भवेत्। तर्हि अत्र विप्रतिषेधः नास्ति। किमर्थं नास्ति? कार्यक्षेत्रं भिन्नम् इति भासते। मम तु भासते दिव् स इति स्थिते यदि हल्याभ्यो इत्यस्य प्रथमं कार्यं भवति तदा अपि दिव औत् भवितुम् अर्हति। उत्तमं। नित्यत्वात् केन उक्तं? केनापि उक्तं? सरस्वती भगिन्या उक्तं। सरस्वती भगिन्या तत्र अन्यस्मिन् गृहे तथा श्रूयते। भगिनी हलिच अपि अस्ति न अत्र प्रसक्तिः? न श्रूयते भगिनी, क्षम्यतां, न श्रूयते। हलिच इत्यस्यापि प्रसक्तिरस्ति इति वदति। हलिच इति वा? वकारान्तधातुः हल् वर्णः। हलिच इत्यस्यापि प्रसक्तिः अस्ति। तत्र का गतिः? हलिच इति कुत्र अस्ति सूत्रं? त्रिपाद्यमस्ति खलु? आं भगिनी, अहं केवलम् उक्तवती यत् हलिच अपि अस्ति, परन्तु पूर्वत्रसिद्धं कारणेन तस्य प्रसक्तिः अत्र न भवति इति। सम्यक् अस्ति, सम्यक् अस्ति चिन्तनं। हलिच इत्यस्यापि प्रसक्तिः अस्ति, परन्तु तत् सूत्रम् असिद्धम् अस्ति इति कृत्वा अत्र चिन्तनं कुर्मः। यतोहि अत्र सूत्रद्वयमपि सपादसप्ताध्यायम् अस्ति। दिव औत् हल्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति सूत्रद्वयं सपादसप्ताध्यायम् अस्ति। हलिच इति तु त्रिपाद्याम् अस्ति इति कृत्वा पूर्वत्र सिद्धम् इत्यनेन असिद्धं खलु? आं भगिनि। अस्तु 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 विजयलक्ष्मी भगिनी, सम्यक्। अत्र भवती किम् उक्तवती इति चेत् दिव औत् इति नित्यसूत्रम् इति कृत्वा तस्य एव प्रसङ्गः हल्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इत्यस्य कार्यं न भवति। अतः अत्र प्रथमं न भवति, अतः औकारादेशः एव भवति प्रथमतया इति उक्तवती। समीचीनं समीचीनं। तर्हि इदानीं वंशी भगिनी वदतु, अत्र अलः विधिः इति किञ्चित् प्रतिपादयतु। तत्र किं पञ्चमी तत्पुरुषसमासः? तत्र तु तत्र कार्याणि वक्तव्यं न तत्र प्रथमकार्यं न अलः विधिः इति पञ्चमी तत्पुरुषसमासः इति कथमस्ति अत्र? अलः अल् वर्णः कः? अस्तु, तत्र दिव औत् इत्यस्मिन् तु प्रथमं तु दिव औत् इत्यस्मिन् परस्य औत् भवति, तस्मात् अनन्तरं द्वौ स औ हल्याभ्यो। अस्तु, तत्र वकारस्य स्थानिवत् भावं कृत्वा इति सकारस्य लोपः स्यात्। अस्तु, तत्र वकारः किमस्ति इत्युक्ते दिव् इत्यस्मिन् यः वकारः अस्ति तस्य स्थाने औकारः आदेशः भवति। तत्र तु द्वितीयकार्यमस्ति, तत्र आदेशः भवति। तस्मात् अनन्तरं औकारस्य स्थाने यदा वकारस्य स्थाने औकारः आदेशः भवति तत्र स्थानिवत् भावेन तत्र वकारः भवति वा इति प्रश्नः। यतोहि तत्र वकारः यदि भवति स्थानिवत् भावेन तस्मात् अनन्तरं हल्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इत्यस्य सूत्रेण तत्र सकारस्य लोपः भवति। परन्तु तत्र वकारः परे
कार्यं भवति इत्युक्ते वकारस्य परे यः सकारः अस्ति तस्य लोपः भवति हल्याभ्यो दीर्घात् चतुश्चतुर्थं हल् इत्यनेन तस्मात् साक्षात् परे अतः तत्र किमस्ति इत्युक्ते वकारस्य अलः विधि पञ्चमी तत्पुरुषसमासः अस्ति इत्युक्ते साक्षात् परे इति कार्यं भवति वकारस्य परे यः सकारः अस्ति तस्य स्थानिवद्भावेन निषेधः भवति इत्युक्ते तत्र वकारः स्थानिवद्भावः न भवति औकारः एव पश्यति अतः तत्र सकारस्य लोपः न भवति अतः तत्र वकारः एव स्थानिवद्भावेन निषेधः भवति इत्युक्ते अत्र अलः विधिः इत्यत्र अल् वर्णः कः अल् वर्णः तत्र वकारः अस्ति वकारः अस्ति वकारस्य साक्षात् अनन्तरं कार्यं यथा भवती उक्तवती वकारस्य साक्षात् अनन्तरं सु इति प्रत्ययस्य लोपः यदस्ति तदेव कार्यमस्ति तदेव कार्यमस्ति अलः विधिः इत्युक्ते अल् वर्णस्य परं कार्यं साक्षात् परं कार्यमस्ति परन्तु अत्र वकारत्वम् औकारे अध्यारोपयितुं न शक्नुमः इति कृत्वा हल्याभ्यः दीर्घस्तुतिस्य पृक्तं हल् इति कार्यं न करोति इति अत्र सारांशः अस्तु समीचीनं तर्हि इदानीं तत्र अपृक्त एकाल् प्रत्ययः इति सूत्रं यदस्ति तद् उमा भगिनी पठतु भगिनी अत्र एकः प्रश्नः क्षम्यताम् अत्र दिव औत् इति नित्यसूत्रम् इति कापि वदति परन्तु तत्र सु इति मम चिन्तनस्य अवसरः न प्राप्तः एव परन्तु हल्याभ्यो इति सूत्रं सकारस्य लोपः वदति तर्हि सकारस्य लोपे परे अपि लोपात् परम् अपि प्रत्ययलोपे इत्यनेन लक्षणं तिष्ठति इति कृत्वा दिव औत् इति नित्यसूत्रम् इति वा इति चिन्तनं वा न पुनः वदतु तत्र दिव औत् इति प्रथमतया भवति चेत् वकारस्य औकारादेशः भवति तदनन्तरं हल्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इति वा न पुनः वदतु भवती किम् उक्तवती तर्हि हल्याभ्यो इत्यनेन सकारस्य लोपः इति उक्तमस्ति प्रथमतया तद् भवति वा सकारस्य लोपः न दिव औत् इति नित्यसूत्रम् इति उक्तं खलु तर्हि नित्यरूपेण यदा नाम सकारस्य लोपात् अनन्तरमपि दिव औत् इति सूत्रस्य कार्यं भवेत् इति खलु इत्युक्ते भवती किं वदति इति चेत् हल्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इति प्रथमतया भवति चेत् सुलोपः भवति इदानीं दिव् इति शब्दः अस्ति तत्र इदानीमपि सुप्रत्ययः परः अस्ति प्रत्ययलोपे प्रत्ययलक्षणम् इति सुप्रत्ययः अस्ति इति कृत्वा द्वितीयसोपाने दिव औत् इति कार्यं दिव औत् इति कार्यं करोति इति वदति खलु इति चिन्तनं वा इति मम प्रश्नः न इति चिन्तनं तथा नास्ति भगिनी किं वदति इति चेत् दिव औत् इति सूत्रं नित्यसूत्रम् इति वदति इत्युक्ते तत्र हल्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इत्यनेन कार्यं भवति चेत् तदनन्तरमपि दिव औत् इत्यस्य कार्यं भवति प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन दिव औत् इत्यस्य कार्यं प्रथमतया अपि भवितुम् अर्हति इति अस्ति इति कृत्वा तत्र नित्यसूत्रम् अस्तु अन्यः एकः प्रश्नः तत्र दिव औत् इत्यस्मिन् औकारस्य आदेशात् परम् इको यणचि इति सूत्रम् आगच्छति इति तत् सूत्रस्य प्रसक्तिः कस्मिन् काले भवति प्रथमकाले वा अस्माकम् अवधानं तत्र नास्ति एव यस्मिन् कस्मिन्नपि काले भवतु नाम अस्माकम् अवधानं तत्र नास्ति अस्माकम् अवधानं केवलं वकारे अस्ति अपि च वकारस्य स्थाने यः औकारः अस्ति तस्य विषये एव अस्माकम् अवधानं मध्ये इको एणचि वा भवतु अन्यत् किमपि भवतु तत्र अस्माकम् अवधानं नास्ति किमर्थम् इति चेत् हल्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इति सूत्रस्य निमित्तेषु वकारः अस्ति अपि च सु इति प्रत्ययः अस्ति केवलं तत्र एव अस्माकम् अवधानं न तु अन्यत्र अस्तु अस्तु धन्यवादः भगिनी अत्र अपवादबलेन दिव औत् कार्यं करोति इति वक्तुं न शक्यते वा कस्य अपवादः हल्ङाभ्यो दीर्घश्रुतिस्य पृक्तं हल् इत्यस्य इति हल्ङाभ्यो दीर्घात् इत्यस्य अन्यत्र लब्धावकाशः अस्ति यत्र
हलन्तम् अङ्गम् अस्ति तत्र सुप्रत्ययः परे अस्ति चेत् तस्य लोपः भवितुमर्हति किन्तु दिव औत् इत्यस्य तु पर्टिक्युलर्लि यत्र दिव् इति धातोः कृते वकारस्य औतादेशः इति उक्तत्वात् तस्य लब्धवकाशः अन्यत्र कुत्रापि नास्ति खलु इति दिव अपवादत्वं वक्तुं समानस्थानं भवेत् अत्र तु समानस्थानं तत् समीचीनं तत्र एकं तु वकारस्य विषयः अस्ति अन्यत्र तु सुलोपः अस्ति तदपि अस्ति विषयः एकत्र एव परन्तु एकत्र एव सूत्रद्वयं तु आयाति तदपि अस्ति एकस्मिन्नेव काले दिव औत् अपि च हल्ङ्गाभ्यो दीर्घसूत्रस्य प्रथम हल् इत्यनयोः प्रसक्तिः तु अस्ति एकस्मिन् काले अस्ति परन्तु स्थानं समानं भवेत् अपवादत्वम् इति अपवादत्वं वक्तुम् इच्छामः चेत् स्थानं समानं भवेत् अपि च हल्याभ्यो दीर्घसूत्रस्य पृक्तं हल् इत्यस्य कार्यक्षेत्रं बृहत् अस्ति दिव औत् इत्यस्य सब्सेट् अस्ति इति तथा नास्ति खलु अत्र सब्सेट् अस्ति वा अत्र सब्सेट् अस्ति वा अत्र सब्सेट् इति हल् इति अस्ति दिव् अस्ति किन्तु तस्य स्थाने औत् वकारस्य स्थाने औत् आदेशः इति उक्तत्वात् अत्र सब्सेट् इति नास्ति सब्सेट् इति नास्ति अतः अपवादत्वस्य चिन्तनमेव नास्ति अत्र अपवादत्वस्य चिन्तनम् इति चेत् तत्र निमित्तं समानं भवेत् अथवा तत्र स्थानी समानं भवेत् तदानीमेव अपवादत्वस्य चिन्तनम् अत्र तु तथा नास्ति खलु एकस्मिन् स्थले द्वयोः सूत्रयोः प्राप्तिः भवेत् तस्मिन् काले एकस्मिन् स्थाने नास्ति अतः अपवादत्वम् इति न वक्तुं शक्यते अपवादत्वस्य प्रसङ्गः अस्तु उमा भगिनी अपृक्त एकाल् प्रत्ययः इति सूत्रं पठतु अपृक्त एकाल् प्रत्ययः यस्य प्रत्ययस्य एकैव अल् तस्य अपृक्तसंज्ञा भवति एकश्च असौ अल् एकार् कर्मधारयः अपृक्तः प्रथमान्तम् एकाल् प्रथमान्तं प्रत्ययः प्रथमान्तं त्रिपदमिदं सूत्रं स्वयं सम्पूर्णम् एकाल् प्रत्ययः अपृक्तः अत्र एकाल् एक अल् वर्णः अस्ति तदेव एकाल् अपृक्तसंज्ञा तस्य अपृक्तसंज्ञा भवति तदेव एकाल् अपृक्त एकाल् प्रत्ययः इति वदति अत्र एकश्च असौ एकासौ अपृक्तप्रथमान्तं सर्वं प्रथमान्तं एकाल् प्रथमान्तं प्रत्ययः प्रथमान्तं त्रिशब्दमिदं सूत्रं तु एकाल् प्रत्ययः अपृक्तः समीचीनम् एकाल् प्रत्ययः अपृक्तः सम्यक् इति संज्ञासूत्रम् इदम् अस्तु भगिनि धन्यवादः इदानीम् अरुणा भगिनी एकवारं पुनः वदतु अत्र अस्मिन् प्रसङ्गे कालत्रयं किं दिव औत् इत्यत्र प्रसङ्गे ओके भगिनि अत्र प्रथमम् अस्ति स्थाने अस्ति वकार देवयोगः द्वितीयक अस्ति वकारस्थाने औकारः भवति तदनन्तरं हल्नाभ्यो दीर्घात् श्रुतिस्य हल् सूत्रेण सूत्रं वदति हल् वर्ण अस्ति चेत् अनन्तरं सुप्रत्यय अस्ति चेत् सकार प्रत्ययलोपः भवति इति सकारस्य लोपः भवति इति अतः परन्तु स्थाने मूलस्थाने वकारः परन्तु अन्यत्र औकारः अस्ति औकार स्थाने अल्वर्णस्थाने अन्य सकारलोपः भवितुं न शक्यते
सकारलोप अपेक्षितं हल् वर्णः, परन्तु आदेशे हल् वर्णः नास्ति, केवलम् औ अस्ति, ततः वकार लोपः न भवति। वकारस्य अध्यारोपः न भवति खलु? सम्यक् सम्यक्। हल्याभ्यो दीर्घश्रुतिस्य पृक्तं हल् इत्यस्य कार्यं न भवति, कार्यं निषिद्धम् अस्ति। सम्यक् भगिनि, भवती अवगतवती, सम्यक्। अस्तु, तर्हि विनय महोदय अवगतं वा? महोदयेन भगिनि स्थाने तु अस्ति व हलन्त, आदेश अस्ति औ, तर्हि प्रश्नः उदेति यदि स्थानिवत् भवति तर्हि आदेश व भवति, व हलन्त भवति, परन्तु यदि व हलन्त भवति तर्हि प्रश्नः उदेति अल् विधि भवति या न भवति। अल् विधि अपेक्षता नास्ति, केवल अनल् विधि कारणेन स्थानिवत् भवति, अल् विधि कारणेन स्थानिवत् न भवति, तर्हि एव औ तिष्ठति। यदि औ तिष्ठति तर्हि कः भवति? देव भवति। परन्तु प्रश्न उदेति प्रमाणकः, यदि अल् विधि अस्ति वा न अस्ति, तर्हि विधिसूत्र अस्ति हलन्त्याभ्यः दीर्घात् श्रुति अपृक्तं हल सूत्र अस्ति, परन्तु कोऽपि अवसरः नास्ति। यदि व न भवति तर्हि औ तिष्ठति, परन्तु अत्र विधिसूत्र आधारेण सहलन्त लोपः न भवति, तर्हि एव भ्यौ भवति। सम्यक् समीचीनं। शुभदा भगिनी, किमपि वक्तव्यं वा? अत्र भवत्याः सम्पूर्ण चिन्तनं न श्रुतं, तत्र मध्ये एव वयम् अन्यस्यां दिशि सम्यक् एव आसीत्, परन्तु मम चिन्तनम् अहम् आरब्धं कृतवती, परन्तु मध्ये एव केचन उक्तवन्तः मम चिन्तनस्य अवसरः एव I got diverted. नास्ति चिन्ता, इदानीम् अवगतं खलु? अवगतम्। अस्तु, अपि तदेव चिन्तनं भवितुम् अर्हति, परन्तु तत् अवसरः न प्राप्तः इति। अस्तु, क्षम्यताम् भगिनी, विजयलक्ष्मी भगिन्याः आग्रहः अस्ति वक्तुम्। अस्तु, तर्हि अत्र स्थगनं कुर्मः। धन्यवादः, नमस्कारः। धन्यवादः भगिनी, नमस्कारः।